भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः ॐ नमो व्यासपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः भद्रं कर्णे कृष्णयामदेवाः भद्रं पश्ये माक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवांसस्तनोभिः व्यजेम देवैतैर्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः तच्चैवोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् षण् अस्तद्विपदे षण् चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वम् यद्भूतं यच्छमव्यम् उदामृतस्त्वस्येषानः यदन्येनातिरोहति एतावानस्य महिमा अथो जायागश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽतोऽयि पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वं यत्रामृत साशनानशने अभि तस्माद्विराट जायत विराजो अधिपुरुषः स जातो अत्यच्छत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषाः देवायज्ञमतन्वता वसन्तो अस्यासीदाज्यम् ग्रीष्मयुग्मशरद्रविः सप्तास्यासं परिदयः त्रिसप्तसमिदकृताः देवायज्ञतन्वानाः अवत्नन् पुरुषं पशुं नैयज्ञं परिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्चये तस्माद्यज्ञात् सर्वबुधः संमृतं पृषदाज्यं पशुगुस्ताविश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्चये तस्माद्यज्ञात् सर्वबुधः ऋचस्सामानि जग्निरे चन्दांसि जग्निरे तस्मात् रजस्तस्मादयत तस्मादश्वा अजायन्त एके च भयादतः गावोः जग्निरे तस्मात् स्वस्माज्जाता गावयः यः पुरुषं यदधुः अधिना व्यकल्पयन् मृगं किमस्य कौ बाहु कावूरूपादा उच्यते ब्राह्मण अस्य मुखमासीत् बाहुराजन्यकृतः पूरो तदस्य यद्वैश्यः पद्व्यागुंशोद्र अजायत चन्द्रमा मनसो जातः चक्षोसूर्य अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शेषाद्यौ समवर्तत पद्भ्याम् भूमिर्दिश श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य लीनः नामानि कृत्वा विबलयदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्र विद्वान् प्रतिषश्चतस्रः त्वमेवं विद्वानमृत इह भवति नान्यः पन्थावयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानस्य जन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यसम्बोधप्रदव्येरसाच्च विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदतद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते
तस्य धीरा परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यातपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवाग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवासन्वशे श्रीश्च ते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनुषाणाम् अहं मनुषाणाम् सर्वं मनुषाणाम् तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं चिकातु भेषजं षण्णास्तु द्विपदे षञ्चतुष्पदे